ॐ श्रीगणेशाय नमः। श्रीहनुमते नमः। श्रीहनुमत्स्तोत्रम्। आपन्नाखिललोकार्ति हारिणे श्रीहनुमते अकस्मादागतोत्पात नाशनाय नमो नमः। वामे करे वैरिभिदं वहन्तं शैलं परे शृङ्खलहारटङ्कं दधानमच्छाच्छसुवर्णवर्णं भजे भवत्कुण्डलमाञ्जनेयम्। विभीषण उवाच सीतावियुक्ते श्रीरामे शोकदुःखभयापः तापत्रयाग्निसंहार आञ्जनेय नमोऽस्तु ते। आदिव्याधिमहामारी ग्रहपीडापहारिणे प्राणापहर्त्रे दैत्यानां रामप्रियहितात्मने संसारसागरावर्त गतनिःश्रान्तचेतसां शरणागतसञ्जीवी सौमित्रप्राणरक्षकः। सुचरित्रः सदानन्दः सर्वदा भक्तवत्सलः सुरद्विषां सुसंहारी सुग्रीवानन्दवर्धनः। य इदं हनुमत्स्तोत्रम् पठेन्नित्यं नरोत्तमः सिद्ध्यन्ति सर्वकार्याणि धनधान्यसमृद्धयः। मृत्युदारिद्र्यनाशं च संग्रामे विजयी भवेत्। लाभं च राजवश्यं च सत्यं पावनकीर्तनम्। परं मन्त्रं परं तन्त्रं परं यन्त्रं निवारयेत्। परविद्याविनाशं च ह्यात्ममन्त्रस्य रक्षकम्। आपन्नाखिललोकार्ति हारिणे श्रीहनुमते अकस्मादागतोत्पात नाशनाय नमो नमः। वामे करे वैरिभिदं वहन्तं शैलं परे शृङ्खलहारटङ्कं दधानमच्छाच्छसुवर्णवर्णं भजे भवत्कुण्डलमाञ्जनेयम्। विभीषण उवाच सीतावियुक्ते श्रीरामे शोकदुःखभयापः तापत्रयाग्निसंहार आञ्जनेय नमोऽस्तु ते। आदिव्याधिमहामारी ग्रहपीडापहारिणे प्राणापहर्त्रे दैत्यानां रामप्रियहितात्मने संसारसागरावर्त गतनिःश्रान्तचेतसां शरणागतसञ्जीवी सौमित्रप्राणरक्षकः। सुचरित्रः सदानन्दः सर्वदा भक्तवत्सलः सुरद्विषां सुसंहारी सुग्रीवानन्दवर्धनः। य इदं हनुमत्स्तोत्रम् पठेन्नित्यं नरोत्तमः सिद्ध्यन्ति सर्वकार्याणि धनधान्यसमृद्धयः। मृत्युदारिद्र्यनाशं च संग्रामे विजयी भवेत्। लाभं च राजवश्यं च सत्यं पावनकीर्तनम्। परं मन्त्रं परं तन्त्रं परं यन्त्रं निवारयेत्। परविद्याविनाशं च
ह्यात्ममन्त्रस्य रक्षकम् आपन्नाखिललोकार्ती हारिणे श्रीहनुमते अकस्मादागतोत्पात नाशनाय नमो नमः वामे करे वैरिभिदं वहन्तं शैलं परे शृङ्खलहारटङ्कम् दधानमच्छाच्छसुवर्णवर्णं भजे भवत्कुण्डलमाञ्जनेयम् विभीषण उवाच सीतावियुक्ते श्रीरामे शोकदुःखभयापः तापत्रयाग्निसंहार आञ्जनेय नमोऽस्तु ते आदिव्याधिमहामारी ग्रहपीडापहारिणे प्राणापहर्त्रे दैत्यानां रामप्रियहितात्मने संसारसागरावर्त गतनिःश्रान्तचेतसां शरणागतसञ्जीवी सौमित्रप्राणरक्षकः सुचरित्रः सदानन्दः सर्वदा भक्तवत्सलः सुरद्विषां सुसंहारी सुग्रीवानन्दवर्धनः य इदं हनुमत्स्तोत्रं पठेन्नित्यं नरोत्तमः सिद्ध्यन्ति सर्वकार्याणि धनधान्यसमृद्धयः मृत्युदारिद्र्यनाशं च संग्रामे विजयी भवेत् लाभं च राजवश्यं च सत्यं पावनकीर्तनम् परं मन्त्रं परं तन्त्रं परं यन्त्रं निवारयेत् परविद्याविनाशं च ह्यात्ममन्त्रस्य रक्षकम् आपन्नाखिललोकार्ती हारिणे श्रीहनुमते अकस्मादागतोत्पात नाशनाय नमो नमः वामे करे वैरिभिदं वहन्तं शैलं परे शृङ्खलहारटङ्कम् दधानमच्छाच्छसुवर्णवर्णं भजे भवत्कुण्डलमाञ्जनेयम् विभीषण उवाच सीतावियुक्ते श्रीरामे शोकदुःखभयापः तापत्रयाग्निसंहार आञ्जनेय नमोऽस्तु ते आदिव्याधिमहामारी ग्रहपीडापहारिणे प्राणापहर्त्रे दैत्यानां रामप्रियहितात्मने संसारसागरावर्त गतनिःश्रान्तचेतसां शरणागतसञ्जीवी सौमित्रप्राणरक्षकः सुचरित्रः सदानन्दः सर्वदा भक्तवत्सलः सुरद्विषां सुसंहारी सुग्रीवानन्दवर्धनः य इदं हनुमत्स्तोत्रं पठेन्नित्यं नरोत्तमः सिद्ध्यन्ति सर्वकार्याणि धनधान्यसमृद्धयः मृत्युदारिद्र्यनाशं च संग्रामे विजयी भवेत् लाभं च राजवश्यं च सत्यं पावनकीर्तनम् परं मन्त्रं परं तन्त्रं परं यन्त्रं निवारयेत् परविद्याविनाशं च ह्यात्ममन्त्रस्य रक्षकम् आपन्नाखिललोकार्ती
हारिणे श्रीहनुमते अकस्मादागतोत्पात नाशनाय नमो नमः। वामे करे वैरिभिदं वहन्तं शैलं परे शृङ्खलहारटङ्कं दधानमच्छाच्छसुवर्णवर्णं भजे भवत्कुण्डलमाञ्जनेयम्। विभीषण उवाच सीतावियुक्ते श्रीरामे शोकदुःखभयापः तापत्रयाग्निसंहार आञ्जनेय नमोऽस्तु ते। आदिव्याधिमहामारी ग्रहपीडापहारिणे प्राणापहर्त्रे दैत्यानां रामप्रियहितात्मने संसारसागरावर्त गतनिःश्रान्तचेतसां शरणागतसञ्जीवी सौमित्रप्राणरक्षकः। सुचरित्रः सदानन्दः सर्वदा भक्तवत्सलः सुरद्विषां सुसंहारी सुग्रीवानन्दवर्धनः। य इदं हनुमत्स्तोत्रं पठेन्नित्यं नरोत्तमः सिद्ध्यन्ति सर्वकार्याणि धनधान्यसमृद्धयः। मृत्युदारिद्र्यनाशं च संग्रामे विजयी भवेत् लाभं च राजवश्यं च सत्यं पावनकीर्तनम्। परं मन्त्रं परं तन्त्रं परं यन्त्रं निवारयेत् परविद्याविनाशं च ह्यात्ममन्त्रस्य रक्षकम्। आपन्नाखिललोकार्ती हारिणे श्रीहनुमते अकस्मादागतोत्पात नाशनाय नमो नमः। वामे करे वैरिभिदं वहन्तं शैलं परे शृङ्खलहारटङ्कं दधानमच्छाच्छसुवर्णवर्णं भजे भवत्कुण्डलमाञ्जनेयम्। विभीषण उवाच सीतावियुक्ते श्रीरामे शोकदुःखभयापः तापत्रयाग्निसंहार आञ्जनेय नमोऽस्तु ते। आदिव्याधिमहामारी ग्रहपीडापहारिणे प्राणापहर्त्रे दैत्यानां रामप्रियहितात्मने संसारसागरावर्त गतनिःश्रान्तचेतसां शरणागतसञ्जीवी सौमित्रप्राणरक्षकः। सुचरित्रः सदानन्दः सर्वदा भक्तवत्सलः सुरद्विषां सुसंहारी सुग्रीवानन्दवर्धनः। य इदं हनुमत्स्तोत्रं पठेन्नित्यं नरोत्तमः सिद्ध्यन्ति सर्वकार्याणि धनधान्यसमृद्धयः। मृत्युदारिद्र्यनाशं च संग्रामे विजयी भवेत् लाभं च राजवश्यं च सत्यं पावनकीर्तनम्। परं मन्त्रं परं तन्त्रं परं यन्त्रं निवारयेत् परविद्याविनाशं च ह्यात्ममन्त्रस्य रक्षकम्। आपन्नाखिललोकार्ती हारिणे श्रीहनुमते अकस्मादागतोत्पात नाशनाय नमो नमः।
वामे करे वैरिभिदं वहन्तं शैलं परे शृङ्खलहारटङ्कम् दधानमच्छाच्छसुवर्णवर्णं भजे भवत्कुण्डलमाञ्जनेयम् विभीषण उवाच सीताभियुक्ते श्रीरामे शोकदुःखभयापः तापत्रयाग्निसंहार आञ्जनेय नमोऽस्तु ते आदिव्याधिमहामारी ग्रहपीडापहारिणे प्राणापहर्त्रे दैत्यानां रामप्रियहितात्मने संसारसागरावर्त गतनिःश्रान्तचेतसां शरणागतसञ्जीवी सौमित्रप्राणरक्षकः सुचरित्रः सदानन्दः सर्वदा भक्तवत्सलः सुरद्विषां सुसंहारी सुग्रीवानन्दवर्धनः य इदं हनुमत्स्तोत्रं पठेन्नित्यं नरोत्तमः सिद्ध्यन्ति सर्वकार्याणि धनधान्यसमृद्धयः मृत्युदारिद्र्यनाशं च संग्रामे विजयी भवेत् लाभं च राजवश्यं च सत्यं पावनकीर्तनम् परं मन्त्रं परं तन्त्रं परं यन्त्रं निवारयेत् परविद्याविनाशं च ह्यात्ममन्त्रस्य रक्षकम् आपन्नाखिललोकार्ती हारिणे श्रीहनुमते अकस्मादागतोत्पात नाशनाय नमो नमः वामे करे वैरिभिदं वहन्तं शैलं परे शृङ्खलहारटङ्कम् दधानमच्छाच्छसुवर्णवर्णं भजे भवत्कुण्डलमाञ्जनेयम् विभीषण उवाच सीताभियुक्ते श्रीरामे शोकदुःखभयापः तापत्रयाग्निसंहार आञ्जनेय नमोऽस्तु ते आदिव्याधिमहामारी ग्रहपीडापहारिणे प्राणापहर्त्रे दैत्यानां रामप्रियहितात्मने संसारसागरावर्त गतनिःश्रान्तचेतसां शरणागतसञ्जीवी सौमित्रप्राणरक्षकः सुचरित्रः सदानन्दः सर्वदा भक्तवत्सलः सुरद्विषां सुसंहारी सुग्रीवानन्दवर्धनः य इदं हनुमत्स्तोत्रं पठेन्नित्यं नरोत्तमः सिद्ध्यन्ति सर्वकार्याणि धनधान्यसमृद्धयः मृत्युदारिद्र्यनाशं च संग्रामे विजयी भवेत् लाभं च राजवश्यं च सत्यं पावनकीर्तनम् परं मन्त्रं परं तन्त्रं परं यन्त्रं निवारयेत् परविद्याविनाशं च ह्यात्ममन्त्रस्य रक्षकम् आपन्नाखिललोकार्ती हारिणे श्रीहनुमते अकस्मादागतोत्पात नाशनाय नमो नमः वामे करे वैरिभिदं वहन्तं शैलं परे शृङ्खलहारटङ्कम्
दधानमच्छाच्छसुवर्णवर्णम् भजे भवत्कुण्डलमाञ्जनेयम्। विभीषण उवाच सीताभियुक्ते श्रीरामे शोकदुःखभयापः तापत्रयाग्निसंहार आञ्जनेय नमोऽस्तु ते। आदिव्याधिमहामारी ग्रहपीडापहारिणे प्राणापहर्त्रे दैत्यानां रामप्रियहितात्मने संसारसागरावर्त गतनिःश्रान्तचेतसां शरणागतसञ्जीवी सौमित्रप्राणरक्षकः सुचरित्रः सदानन्दः सर्वदा भक्तवत्सलः सुरद्विषां सुसंहारी सुग्रीवानन्दवर्धनः। य इदं हनुमत्स्तोत्रम् पठेन्नित्यं नरोत्तमः सिद्ध्यन्ति सर्वकार्याणि धनधान्यसमृद्धयः। मृत्युदारिद्र्यनाशं च संग्रामे विजयी भवेत् लाभं च राजवश्यं च सत्यं पावनकीर्तनम्। परं मन्त्रं परं तन्त्रं परं यन्त्रं निवारयेत् परविद्याविनाशं च ह्यात्ममन्त्रस्य रक्षकम्।